अथ हनुमत्सहस्रनाम स्तोत्रम्। अस्य श्री हनुमत् दिव्य सहस्रनाम स्तोत्र मंत्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः श्री हनुमान् देवताम् आञ्जनेयेति शक्तिः माता त्वजेति दैवतं बीजम्। श्री हनुमानिति मन्त्रः मर्कटराडिति कीलकम् वज्रकायेति कवचम् बलवानिति योनिः दंष्ट्रायुधेति अस्त्रम्। ॐ अञ्जनिशूनवे नमः हृदये। ॐ रुद्ररूपाय नमः शिरसि स्वाहा। ॐ वायुसूताय शिखायै वसतुम्। ॐ अग्निगर्भाय नमः कवचाय हुम्। ॐ रामदूताय नमः नेत्रत्रयाय वौसटम्। ॐ ब्रह्मस्त्रस्तम्भनायेति अस्त्राय पटुम्। ध्यानम् चन्द्राभम् चरणारविन्दयुगलम् कौपीनमुञ्जीधरम् नाभ्याम् वैकटिसूत्रयुक्तवसनम् यज्ञोपवीताव्रतम्। हस्ताभ्यामवलम्ब्य चाञ्चलिमथो हारावलीकुण्डलम्। बिभ्रद्दीर्घशिखम् प्रसन्नवदनम् दिव्याञ्जनेयम् भजे। ॐ हनुमाञ्जनिसूनुर्वायुपुत्रो महाबलः केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः। ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः। शुचिरं मातृगर्भस्थो गर्भवैष्णवसंस्कृतः। ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः। मातृगर्भस्थनरनो हरिध्यानपरायणः। शोणनक्षत्रज सूर्यगीलनः कपिवल्लभः। वज्रदेहिर्महाबाहु जगदाश्वर्यशैशवः। कालेन सह युद्धार्थो कालदण्डप्रहारकः। कालकिङ्करहारी च कालान्तकविमर्दनः। नखायुधः सर्वजयो राणैश्चरयुर्भुजायुधम्। शैलविक्षेपकभुजो क्षेपकः पाटघट्टनः। बालपाशायुधो दंष्ट्रायुधः परमसाहसम्। निरायुधजयो योद्धाम् वनान्दीरपुङ्गवः। अचेतस्वरिपूर्भूतरक्षको नन्दविग्रह। ईशान विग्रह किन्नरेशो गन्धर्वनाशनम्। अद्रिभिर्मन्तकृद्भूत स्नेहन् मेघनिजितः। पुरन्दरधनुच्चेता मातळेर्मदभञ्जनः। ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणो निलः। ऐरावत बलोच्छेदी वृत्रारेर्बाहुभञ्जनः। योगनिद्रा सकृमना जगत्संहारकारकः। विष्णोरागमनोपाय कारणः पुनरुत्थितः। नक्तं चराहितोद्धर्ता सर्वेन्द्रियजितः शुचिः। स्वबलाबल संज्ञातः कामरूपी महोन्नतः।
पिंगलाक्षो महाबुद्धि सर्वस्त्री मातृदर्शक वनेचरो वायुवेगी सुग्रीव राज्य कारण बाली हनन कृत्राज्ञ रामेस्तः कविसत्तमः समुद्र तरुण छाया ग्राहभी सूरशक्तियाम् शीता सुभीषण शुद्धो पावन पवनो नल अति प्रवृद्धो गुणवान जानकी शोकनाशन दशग्रीव वनोत्पाती वनपालक निर्जित बहुरूपो बृहद्रूपो जरामरण वर्जित रक्तकुण्डल ध्रुवधीमान् कनकाङ्गः सुरार्यम् वक्रनासो सुरघ्नश्च रजोहा शहरूपधृक्म् शार्दूलमुखजित् बन्ध रोमहादीर्घजिह्वजित् रक्तरोमावयरिपु शतजिह्वाख्यसूदनम् रक्तलोचन विध्वंसी स्तनीता स्थितवैरिणः शूलदंश्लायितो वज्र कवचारीर्महाभटः जम्बुमाळी हरोक्षग्नोम् कालपाशस्तनस्थितः दशास्य वक्यसन्तापी सप्तमन्त्री सुतान्तकः लङ्कनीदमनः सौम्य दिव्यमङ्गल विग्रह रामपत्न्या शुचो हर्ताम् सङ्ख्यातीतधरालय लङ्काप्रासाद विच्छेदी निःसङ्गो मित विक्रमः एकवीरो महाजङ्घो माळी प्राणापहारक प्रेमनेत्र प्रमथनो कालाग्नि सदृश प्रभ विकम्पन गदारी विग्रहो वीरपुङ्गव विशालरौप्य संहर्ता त्रिशिराक्ष विमर्दनः कुम्भवैरी दशग्रीव दोरतोरविभेदक द्विषक्पतिर्महावैद्यो नित्यामृतकरः शुचिः धन्वन्तरिजगद्भूत औषधीशो विशाम्पतिः दिव्योषधा ध्यानयितामृतबानः जीवनम् सङ्ग्राम जयवर्धश्च लोकपर्यन्तवर्धनम् इन्द्रजित् भूतलोत्पर्णः प्रतापयरवीकरम् माल्यवन्त प्रशमनम् सौमित्रेर्जीवदायकम् स्थूलजङ्गजितः स्थूलो महानाद विनिर्जितः महादंष्ट्रान्तकः क्रोधी महोदर विनाशकृतम् महोरस्क सुरारातिः उल्कामुक निकुन्तनः महावीर्यो जय सूक्ष्म चतुर्वक्त्र विदारणः हस्तीकर्णान्तकः शङ्ख कर्णशत्रुर्महुजलः मेघान्तकः कालरुद्रो चित्रागतिर्जगत्पतिः सर्वलक्षणलक्षण्यो विशजादि प्रतिष्ठितः सर्वलक्षणलक्षण्यो विशजादि प्रतिष्ठितः दूर्गं विलेन कुर्वाणम् प्लवङ्गवरक्षकम् पाताललङ्कागमनो उद्दण्डो नन्दिमोचकः प्रस्थवल्लभ सन्त्राता भीकराक्षि निकृन्तनः भीरीवत शिरच्छेदि व्योमवीक्ष निषूदनः
निर्दोतकाय निर्जैत्र ऊर्ध्ववक्त्र विदूरकम् निर्घोषस्य विध्वस्तो तीव्रघोराननान्तकः आस्फोटक सैन्य विद्वेषी मैत्रावरुणभञ्जनम् जगदेकस्मृद्वीर्यो नीलमेघस्य राज्यकम् रामलक्ष्मणयोरुद्धर्ता तत्सहाय जयस्वम् प्रादुर्होमग्नकृत् सर्व किल्विषो पापनाशनम् गुहप्राण प्रतिष्ठाता भरत प्राणरक्षकः कपिः कपीश्वरः काव्यो महानाटक काव्यकृतुम् शुद्धक्रियाव्रतो गानी गान विद्या विशारदः चतुष्षष्टि कलाध्यक्ष सर्वज्ञः सर्वशास्त्रवितुम् सर्वशक्ति निरालम्बः कूर्म पृष्ठविदारणः ध्वंसरूपः सदा पूज्यो भीम प्राणाभिरक्षकः पाण्डवेशः परब्रह्म परमात्मा परन्तपः पञ्चवक्त्रो हयग्रीवः पक्षिराजो परशिवः नारसिंहः परं ज्योतिर्वराहः प्लवगेश्वरः महुरश्को महातेजा महात्मा भुजविंशति शैलमुद्धृत खङ्गस्व शङ्खचक्रगदाधरः नानायुधधरः शूली धनुर्वेद परायणः आख्यावय शिरोहारी कवची दिव्यवानभ्रू तारकासुत संहारी स्वयंमूर्तिरलाम्बलम् ब्रह्मत्मा ब्रह्मकृत् ब्रह्म ब्रह्मलोक प्रकाख्यणम् श्रीकण्ठ शङ्करस्थाणु परं धाम परागति पीताम्बरधरश्चक्री व्योमकेश सदाशिवः त्रिमूर्त्यात्मा त्रिलोकेशम् स्त्रीगणास्त्रिदिवेश्वरः वासुदेवः परं व्योम परत्तं च परोदयः परं ज्ञानं परानन्दः परो व्यक्तः परात्परः परमार्थ परो ध्येयः परध्येयः परेश्वरः परद्धिः सर्वतो भद्रो निर्विकल्पो निरामयः निरस्वयो निराकारो निर्लेपः सर्वदुःखः ब्रह्मविद्याश्रयो निशो आहार्योपातिरविग्रहः निर्णयश्चतुरोऽनन्तो निष्कलः सर्वभावनः अनयोतीन्द्रियो चिन्त्यो अमिताहारो निरञ्जनः अक्षयः सर्वसंस्पृष्टो सर्वकं चिन्मयः शिवः अच्युतः सर्वफलदो दाता श्री पुरुषोत्तमः सर्वदा सर्वसाखी च सर्वार्थिसायकः सर्वसार सर्वरूप सर्वात्मा सर्वतोमुखम् सर्वशास्त्रमयो गुह्यो सर्वर्थः सर्वकारणः वेदान्तवेद्यः सर्वार्थी नित्यानन्दो महावीर सर्वेश्वरो महाविष्णुर् नित्ययुक्तः सनातनः षड्विष्णोको योगपति योगगम्यः स्वयं प्रभुः
मायापतिर्भुवनर्थो भवबन्धैकमोचकः पुराणः पुरुषः सत्यो तापत्रय विवर्जितः नित्योदितः शुद्ध बुद्धो कालातीतो परादितः पूर्णो जगन्निधिर्हंसः कल्याण गुणभाजनः दुर्जयः प्रकृतिस्वामी सर्वाश्रयमयोतिगः योगिप्रियः सर्वहर स्तारणः स्तुतिवर्धनः अन्तर्यामी जगन्नाथ स्वरूपः सर्वतः समः कैवल्यनाथ कूटस्थः सर्वभूतवसङ्करः शङ्कर्षणो भयकरः कालः सत्य सुखैकभूः अतुल्यो निश्चल साक्षी निरुपाधिप्रियो हरिः नाहं वादो ऋषिकेशः प्रभालाथो जगन्मयः अनन्तश्रीर्विश्ववीर्यम् निःसीमः सर्ववीर्यजितुम् स्वप्रकाश सर्वगतिः सिद्धर्थो विश्वमोहनम् अनिर्लङ्घ्यो महामायः प्रद्युम्नो देवनायकः प्राणेश्वरो जगद्बन्धुः क्षेत्रज्ञस्त्रिगुणेश्वरः क्षरो दुरासदो ब्रह्मम् प्रणवो विश्वसूत्रधृक्म् सर्वानवद्य संस्थेयः सर्वधामा मनःपतिः आनन्दः श्रीपतिः श्रीदः प्राणसत्त्वनियोजकः अनन्तलीला कर्तृज्ञो दुष्प्रापः कालचक्रतुम् आदियातः सर्वसक्तः सर्वदेव सदूर्जितः जगद्धाता जगच्चैत्रो वाङ्मनो जगदार्तिहाम् स्वस्वतश्रीरसूरारिर्मुकुन्दः श्रीनिकेतनः विप्रशम्भो पितामूल प्रकृति सर्वमङ्गलः सृष्टिस्थित्यन्तकृच्छ्रेष्ठो वैकुण्ठः सज्जनाश्रयः अनुत्तमः पुनर्जातो रुद्रादुत्कवचाननः त्रैलोक्यपावनः सिद्धः पादो विश्वधुरन्धरः ब्रह्मा ब्रह्मपिता यज्ञः पुष्पनेत्रातकृत्कविः सर्वमोह सदा पुष्टः सर्वदेव प्रियो विभुः यज्ञत्राता जगत्सेतुः पुण्यो दुष्प्रनाशनः सर्वदुष्टान्तको साध्यो यज्ञेशो यज्ञभावनः यज्ञफलदो सर्पश्रेयद्विजप्रियः वनमालि सदा पूत चतुर्मूर्तिः सदार्चितः मुक्तकेशः सर्वहितो देवसारसदप्रियः अनिर्देश्यवपुः सर्व देवमूर्ति चतुर्भुज अनन्तकीर्तिः निस्सङ्गो सर्वदेव शिरोमणिः परार्थकर्ता भगवान् स्वार्थकर्ता तपोनिधिः
गुह्या शदोदीर्ण बुद्धिक्षय विवर्जिता साधर्मको सदा शान्तो विश्वारातो वृषा कपिर्भक्तपराधीनः पुराणः कुलदेवताम् माया वानर चारित्र्यः पुण्यश्रवण कीर्तनः उत्सवोऽनन्तमाहात्म्यः कृपालुर्धर्मजीवनः सहस्रनाम विज्ञेयो नित्यतृप्तः सुभद्रकः एकवीरो महोदारः पावनो उग्रवीक्षणः विश्वभोक्ता महावीरः कर्ता नाद्भुतभोगवान् त्रियुगः शूलविध्वंसी सामसारः सुविक्रमः नारायणो लोकगुरुर् विश्वक्षेनो महाप्रभु यज्ञसारो मुनिस्तुत्यो निर्मलो भक्तवत्सलः लोकैकनायकः सर्वः सजानामन्यसाधक मोक्षदोऽखिललोकेशः सदा ध्येयस्त्रिविक्रमः माता हितः त्रिलोकात्मा नक्षत्रे चक्षुधामः सप्तब्रह्मादयासार कालमृत्यु निवर्तकः अमोघास्त्रः स्वयं व्यक्तः सर्वसत्यं शुभैकधृक् सहस्रबाहुरव्यक्तः कालमृत्युनिवर्तकः अखिलाम्भो निधिर्दति सर्वविघ्नन्तको विभुः महावराहो नृपतिर् दुष्टभूदैत्यमन्मथः महादंष्ट्रायुधः सर्वः सर्वजित् भूरिविक्रमः अभिप्रायत्तदारोग्यः सर्वमन्त्रैकरूपवान् जनार्दनो महायोगी गुरुपूज्यो महाभुज भैरवाडम्बरो दण्डः सर्वयन्त्रविधारणः सर्वाद्भुतो महावीर कराळ सर्वदुःखः अगम्यो परिसद्गम्यो अनन्तः संकर्षण प्रभु अकम्पनो महापूर्णः शरणागतवत्सलः अगम्यो योद्भुतबलः सुलभो जयति जयः हरिकोलाहलो भद्रधरः सर्वाघनाशनः धीरोद्धारः सदा पुण्यो पुण्यं गुणगणेश्वरः सत्यव्रतः पूर्वभासी शरणत्राणतत्परः पुण्योदयः पुराणेज्यो स्मितभद्रो महाहरि मितभासि व्रतफलो योगानन्दो महाशिवः आधारनिलयो जह्नो वातातीतोऽति निद्रः भक्तचिन्तामणिर्वीर दर्पः सर्वपूर्वकः युगान्तः सर्वरोगघ्नः सर्वदेवमयः पुरः ब्रह्मतेजः सहस्राक्षो विश्वश्लाघ्यो जगद्वसः आदि विद्वान् सुसन्तोष
चक्रवर्तीर्महानिधिः अद्वितीयो बहिष्कर्ता जगत्त्रय पवित्रितः समस्त पातकध्वंसि क्षोणीमूर्तिकृतं तजितम् त्रिकालजैवो जगताम् भगवद्भक्तिवर्धनः असख्यो श्रीमयो ब्रह्मचारी मयभयापहम् भैरवेश्च चतुर्वर्णम् शितिकण्ठयशप्रदम् अमोघवीर्यो वरदो समग्रः काश्यपान्मयः रुद्रचण्डी पुराणर्षिर्मण्डनो व्याधिनाशकृतुम् अद्य सनातनसिद्धः सर्वश्रेष्ठो यशः पुमान् उपेन्द्रो वामनोत्साहो मन्यो विस्पान्निशोधनम् अनन्यासात्मतं श्रेष्ठो राज्यदेशगुणान्नवः विशेषोऽनुत्तमो मेधा मनोवाक्काय दोषः आत्मवान् प्रतितः सर्वम् भद्रो ग्राह्यो भयप्रदः भोगदोतीन्द्रियः सर्वः प्रकृष्टो धरणीजयः विश्वभूर्ज्ञानविज्ञान भूषितादर्थिमात्मजः धर्माध्यक्ष कृताध्यक्षो धर्माधर्म धुरन्धरः धर्मद्रष्टा धर्ममयो धर्मात्मा धर्मपालकः रत्नगर्भश्चतुर्वेदो वीरशीलो क्रीडार्तनः दैत्यासाखण्डनो वीर बाहुर्विश्वप्रकाशकः देवदूत्यात्माजो भीम सत्यार्थोऽखिलसाधकः ग्रामाधीशो दयाधीशो महामोहतमिस्रहम् योगस्वामी सहस्राङ्घ्रिर् ज्ञानयोगसुधामयः विश्वजित् जगतः शास्ता पीठकौपीनधारणम् अहीर्नभावकुपितो विश्वरेता अनाकुलम् चतुर्युगः सर्वशून्यः स्वस्थो भोगमहप्रदः आश्रमाणाम् गुरुश्रेष्ठो विश्वात्मा चित्ररूपिणः एकाकी दिव्यद्रविणो इन्द्रो शेषादिपूरुषः नराकृतिर्देवमन्यो महाकाय शिरोभुजः अनन्तप्रलयः स्थैर्यो बालीयो दुष्टमोहनः धर्माङ्कितो देवदेवो देवार्थः श्रुतिगोपकः वेदान्तकर्ता दुस्तघ्नो श्रीधनः सुखदः प्रभुः शौरीः शुद्धमनः शुद्ध सर्वोत्कृष्टो जयध्वज धृतात्मा श्रुतिमार्गे सह कर्ता सह सामवेदरातम् मृत्युञ्जयः पुराद्वेषिम् रुद्रराट्छन्दसाम्बरः विद्याधरः पूर्वसिद्धो दान्तश्रेष्ठो सुरोत्तमः श्रेष्ठो विधिर्बद्धशीरो गन्धर्वः कालसङ्गमः
विध्वस्तमोहनोऽध्यात्वा कामधेनु सुदर्शनम् चिन्तामणि कृपाचार्यो ब्रह्मराट कल्पपादपः दिनं पक्षो वसन्तोर्तुर्वत्सरः कल्पसंज्ञकः आत्मतत्त्वाधिपो वीरः सत्यः सत्यप्रवर्तकः अध्यात्मविद्या ओंकारः सगुणोऽक्षरोत्तमः गणाधीशो महामौनि मरीचिर्फलभुग्जगुः दुर्गमो वासुकीर्बर्हिर्मुकुन्दो जनतां प्रति प्रतिज्ञा साधको मेघः षण्मार्गः सूक्ष्मगोचरः भरतश्रेष्ठचित्तर्थो गुह्यो रात्रि प्रयातनः महासनो महेश्वासो सुप्रसादः शुचिस्रवाः सांवर्तको बृहद्भानुर्बरारोह महाद्युतिः महामूर्धातिभ्राजिष्णुर्भूतकृत्सर्वदर्शनः महाभोगो महाशक्तिः शमात्मा सर्वधीश्वरः अप्रमेयः समावर्तः विघ्नहर्ता प्रजाधरः चिरञ्जीवः सदा वर्षि दुर्लभः शोकनाशनः जीवितात्मा महादत्तो सुस्तनः सर्वविजयी चिरञ्जीवः सदामर्षि दुर्लभः शोकनाशनः जीवितात्मा महागर्तः सुस्तनः सर्वविजयी कृतकर्मा विधेयात्मा कृतज्ञः समितोर्जितः सर्वप्रवर्तकः साधु सहिष्णुर्निधनो वसु भूगर्भो नियमो वाग्मी ग्रामणीर्भूतकृत्समः शुभजस्तारणो हेतु शिष्टिष्टः प्रियवर्धनम् कृतागमो मीतभयो गुणभृत्सर्वरीकरम् दृढ सत्त्वविधेयात्मा लोकबन्धु प्रजागरम् सुषेणो लोकसारङ्गः सुभगो द्रविणप्रदः गभस्तिनेमिः कपिशो हृदीशः स्तन्तुवर्धनः भूषयः पिङ्गलो नर्दो वैक्रमो वंशवर्धनः विरामो दुर्जयो मानि विश्वहास पुरातनः आरौद्रः प्रग्रहो मूर्तिः सुभङ्गो दूर्धरोत्तमः वाचस्पतिर्निवृतात्मा क्षेमकृत् क्षोमिनाम्बरः महारः सर्वचक्षुर्निग्रहो निर्गुणो मतः विस्तरो मेधजो बभ्रुः सम्भाव्यो नामयो ग्रहाम् अयो निजोर्चितोर्दीर्णः स्वमेधार्पितो गुहीम् निर्वाण गोपतिर्दक्षः प्रियार्हो शान्तिदः कृशम् शब्दातिगः सर्वसः सत्यमेधा सुलोचनः
निरतिर्महाकर्म कविवर्चः प्रजापति कुण्डली सत्पथाचारः शङ्खेम बिरजो तुलः दारुणः करनिर्वणः सदायुपप्रियो वट दारुणः करनिर्विर्णः सदायुपप्रियो वट मंदगामी मंदगतिर्मन्दवासरतोऽसितः वृक्ष शाखाग्र संचारी कोटि सिंहैकसत्त्वनः सदाञ्जलिपुटो गुप्तः सर्वज्ञकभयापः स्थावरः पेशलो लोकः स्वामी त्रैलोक्य साधक अत्याहारी निराहारी शिखावान मारुतासनः अदृश्यः प्राणनिलयो व्यक्तरूपो मनोजवः अभिप्रायो भगो दक्षः पावनो विश्वभञ्जनम् अर्हो गम्भीरः प्रियकृत्स्वामी चतुरविक्रमः आपदोद्धारको धूर्यो सर्वभोगप्रदायकः ॐ तत्सदिति निर्दिष्टम् श्रीहनुमन्नाम पावनम् दिव्यं सहस्रनामाख्यं स्तोत्रं त्रैलोक्यपावनम् इदं रहस्यं भवता मर्त्यस्माकं यथाविधिम् उक्तं लोके विभुर्भूत्वा भक्तियुक्तेन चेतसाम् एतन्महासंहितायां वा तन्नाम सहस्रकम् स्तोत्रं वा कवचं वापि मन्त्रं वा यो नरः सदा त्रिवर्षं वापि वर्षं वा जपे सर्वासहीव च स सर्वैर्मुच्यते पापैः कल्पकोटिशतोद्भवैः मूर्जे वा पुस्तके वेदम् लिखित्वा जः पुमां शुचिः मन्दवारेषु मध्याह्ने पूजयेद् भक्तिपूर्वकम् अपूपानर्पयेदासु सर्वान् कामान् वाप्नुयात् इदं वै लिखितं यैश्च श्रुतं यैः पठितं सदा यैश्च प्रख्यापितं लोके अष्टैश्वर्याणि सर्वशः सर्वाण्यपि च पुण्यानि सिद्ध्यान्त्यत्र न संशयः शृङ्खलाबन्धमुख्यानि कारागृहभयानि च क्षयापस्मारकुष्ठादि महारोगाश्च येऽपि च एतत्सर्वं विहायासु गच्छन्ति शतताभयम् राज्य विध्वत्सभायां च रिपून् कर्षति निश्चयः कलहे जयमाप्नोति सन्तोषो भवति ध्रुवम् ब्रह्मराक्षस गन्धर्वैर्वेताळा घृणरेवतीम् पूतनादिर्महाभूताः पलायन्ते च दूरतः परेण कृत यन्त्राद्य शीघ्रं नश्यन्ति भूतले योजनद्वादशायास पर्वतं परिवेष्टितः शस्यानां परिमाणेन सिद्धिर्भवति सर्वदा चौराग्न्योदक सर्वादि भयानि न भवन्ति च हासक्रियते येन हस्ता
भवति नाशनम् तस्य उक्तानि एतानि फलानि विविधानि च भवन्ति विपरीतानि सर्वाण्यनुदिनं क्रमात् तस्मादिदं सोचारित्यं नित्यं तत् भक्तिपूर्वकम् पठन्तमुपगम्येति भयपोषणपूर्वकम् वदामीदं निजमिदं निजं शृण्वन्तु मुनयः इति हनुमद्वज्रकवचपूर्वक दिव्यसहस्रनाम स्तोत्रम् सम्पूर्णम्। ॐ श्री हनुमते नमः। ॐ श्री हनुमते नमः। ॐ श्री हनुमते नमः।